दैत्येश्वरतनु येन तीक्ष्णानेकहस्तेभ्यः हस्ता हस्तानां नखरेभ्यः दैत्येश्वरः हिरण्यकशिपुः हिरण्यकशिपोः तनुं शरीरं किं कृतं भिन्नम् और स्वतः अतनुः स्वतः अशरीरं यद्वा अवस्तुभूतम् अतनु इति तत्र भगवान् यदानीं हिरण्यकशिपुं विदारयन्नासीत् तदानीं किमभूत् यद् हिरण्यकशिपोः भगवता तस्य शकलानि हिरण्यकशिपोः शरीरस्य शकलानि भगवतः नृसिंहस्य नखरेषु विलीनानि। हिरण्यकशिपुः कीदृशः आसीत् योजी बॉबी भट्ट जी जानाति? जी हाँ मित्र। हिरण्यकशिपुः कति विशालः आसीत्? बहु विशाला और पते कति विशालः? पर्वताकारः। మేము జన कारण एकवारं रावणः पाताललोकं गतः। कः? रावण रावणे बलिः रावणः गतः। रावणः रावणः पाताललोकं गतः। स तु मार्गे तत्र पाताले तेन एकः तत्र भगवान् विष्णुः किं किं कुर्वन् आसीत् तत्र प्रहरी आसीत् पाताललोके। यतोहि बलिना तत्र भगवान् प्रार्थितः यद् भवान् मम राज्यस्य प्रहरी भूत्वा तत्र स्थास्यते। यदानीं बलिं मिलितुं रावणः गतः तो तदानीं स पृच्छति तं राजानं मिलित्वा तत्र पृच्छति अग्रे ये दौवारिकः भवता कः नियुक्तः खरवः वामनः वराकः स दौवारिकः लागुडिकः कः खलु बाली बलिः रावणम् एकं विशालचक्रस्य पुरतः नीतवान् सुवर्णमयम् एकम् अतीव दीर्घं चक्रं वर्तुलाकारम् आसीत्। अहं ज्ञापयिष्यामि मम दौवारिकः लागुडिकः कः भवति किन्तु आदौ एनम् उत्थाप्यत रावणः महता जवेन तम् उत्थापयितुम् आरभत किमपि तिलमात्रम् अपि तस्य तं विस्थापयितुं न शक्नोत्। पश्चात् लज्जितः सन् रावणः बलिं पृच्छति ये किमासीत् अतीव महत् गुरुः अस्य भारः अत्यधिकं वर्तते कथयति एकवारं त्रेतायुगे मम पूर्वजस्य मम पूर्वजः कः प्रह्लादः तस्य रक्षणार्थं कश्चित् युद्धः जातः। हिरण्यकशिपुः मम पूर्वजः बलि वैरोचनीः वैरोचनः बलिः प्रह्लादः एकतमः आसीत्। तृतीयः बलिरभूत्। तो यदानीं भगवतः नृसिंहेन मम प्रपितामहः मारितः तदानीं तस्य करणात् एकः सुवर्णकुण्डलं भूमौ निपतितम्। सुवर्णकुण्डलं भूमौ निपतितं तस्य सुवर्णकुण्डलस्य यत् यत् गुरुत्वं वर्तते यत् त्वया चालितुम् अपि न शकितम्। रावणः तं सुवर्णकुण्डलं वर्तुलाकारं हिरण्मयम् एकतिलमात्रमपि चालितुं न शक्नोत्। तो यस्य सुवर्णकुण्डलम् आसीत् तस्य दैर्घ्यं कियत् भविष्यति? क्यों जी बॉबी जी? जी जी होदा ये कथा ज्ञायते? न न ज्ञायते। तो यस्य सुवर्णकुण्डलं रावणसदृशः बलिष्ठः तिलमात्रमपि चालितुं न शक्नोत् तस्य शरीरस्य कलेवरस्य दैर्घ्यं यद्वा तत्र कियद्मान् भविष्यति। तादृशः हिरण्यकशिपुः यदानीं तस्य निग्रहः भगवान् सिंहः तं विदारयन् आसीत्
तस्य शकलानि भगवतः नृसिंहस्य कलेवरे प्रविलीनानि। तो भगवान नृसिंहावतार अवलोकयति क्वगतः संवराकः हिरण्यकशिपु उच्चैः च अट्टहासं करोति। तो तादृशः भगवान नृसिंहः संभिन्नं भिन्नदैत्येश्वरतनुमतनुं नारसिंहं नमः। नृसिंहस्य भगवतः नरसिंहमनुं धियैव पूर्वम् अमुं नृसिंहं पूर्वं धियैव बुद्ध्या एव। वस्तुतः यदि नृसिंहः क्वचित् भगवतः साक्षात् प्राकट्यं ये स्यात् तर्हि तु जीवितः लोकः नृसिंहममुं धियैव पूर्वं प्रणिपातार्घ्यकपाद्यमाचमाद्यैः प्रयजेत। सर्वादौ बुद्ध्या एव ईदृशं नृसिंहं बुद्ध्या ध्यायन् ध्यानं ध्यायन् नृसिंहं बुद्ध्या एव प्रणिपातं कुर्यात्। अर्घ्य पाद आचमन अर्घ्यम अर्घ्यकपाद्य साचमनात्यै। तत्र पाठक्रमा बलीयान् भवति। तत्र छन्दानुरोधेन अत्र विक्रमः वर्तते। सर्वादौ पात्यं तदनन्तरम् अर्घ्यं तदनन्तरम् आचमनीयम्। तदनन्तरं पणिप्रातः प्रयजेत सह गन्धपुष्पधूपादिभिरेवं प्रवरेष्टनित्यगीतैः सुविशदमतिरथ बहिरपि सम्यक् सम्पूज्य वैष्णवं पीठम्। तत्रावाह्य च नरहरिम् उपचारैः सम्यगर्चयेत् प्रवरैः अङ्गैः प्रथमावृत्तिरपि पक्षीन्द्रानन्दशर्वकमलभवैः। तो तदनन्तरम् एवं भगवन्तं नृसिंहं मनसा एव समर्च्य तदनन्तरं तस्य वैष्णवं पीठं पूजयेत्। अत्र वैष्णवपीठ इत्यनेन ये विमला उत्कर्षणी ज्ञाना क्रिया बुद्धिदा इत्यादि शक्तिभ्यः नवशक्तिभ्यः एकं पीठः भवति वैष्णवपीठं। तो तत्र यदि स्मार्तरीत्या अर्चना क्रियते तर्हि धर्म अधर्म ज्ञान वैराग्य ऐश्वर्य अनैश्वर्य और ऐश्वर्यम् अनैश्वर्यं च एवं भवति। पादम् और फलकं परिकल्प्य अथवा वैष्णवं पीठं भवति वासुदेव संकर्षण प्रद्युम्न अनिरुद्ध सर्वादौ अन्तर्यामी व्यूह तदनन्तरं चतुर्व्यूह तदनन्तरम् अवतारः। तो अत्र अवतारेषु नृसिंहं भगवन्तं परिकल्प्य तस्य पूजनार्चनादिकं करणीयम्। तत्रावाह्य च नरहरिम् उपचारैः सम्यगर्चयेत् प्रवरैः अङ्गैः प्रथमावृत्तिरपि। हृदयाय नमः शिरसि स्वाहा शिखाय वश्यति भवति अङ्गैः। तो उग्रं वीरं हृदयाय नमः उग्रं वीरं महाविष्णुं शिरसि स्वाहा ज्वलन्तं सर्वतोमुखं शिखायै वषट्। नृसिंहं भीषणं भद्रं कवचाय हुं नृसिंहं भीषणं मृत्युं नमाम्यहं नेत्रत्राय वषट्। अब संपूर्णम् उच्चार्य उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युं नमाम्यस्त्राय एवं अङ्गैः प्रथमावृत्तिः। पक्षीन्द्र अनंत शर्व कमल भवैः द्वितीयावृत्ति। गरुड़ः अनन्तः शर्वः शर्वः शिव एव भवति अन्यत् किमपि वा। शर्वः रामचन्द्रमहाभागः शिव एव भवति। एवम् आचार्य शिव एव सर्व सर्वस्य शिवः शर्व कमल भवैः सह श्री हिरी धृति पुष्टिभिः अपरोक्ता द्वितीयावृत्ति। श्री हिरी धृति पुष्टिभिः द्वितीयावृत्तिः। तृतीयावृत्तिः लोकपालकैरन्या इंद्राग्नियम निरति वरुण वायु सोम ईशान ब्रह्म अनंत एभ्यः द्वितीयावृत्तिः। प्राग प्रत्यज्ञ यमशशिनां दिगाश्रिता मूर्तयो नलादिषु च शुशक्तय इत्येवं भक्त्या परया युतो अर्चयेत् देवम्। प्राक् पूर्वस्यां पूर्व दिशायां प्रत्यक् पश्चिम दिशायां यम दक्षिण दिशायां शशिनां सौम्य दिशायां सौम्य दिशि मूर्तयो अनलादिषु च स्युः। तत्र अनलाः दिग्
शशि अग्निः सूर्यः शशिः इत्यादिषु अपि भगवतः नृसिंहस्य पूजनं क्रियते। स्युः शक्तय इत्येवं भक्त्या परया युतो अर्चयेत् देवम्। परया भक्त्या युतः देवं नृसिंहम् अर्चयेत्। 32,000 अधिकृतैर्भवेत् पुरश्चरणम्। अस्य मन्त्रस्य 32,000 पुरश्चर्यं भवति। तत्र कलो द्विगुणितम् इति रीत्या ब्राह्मणेभ्यः कति जाता 68 चतुष्षष्टि परिमितं भवति अस्य। यदि होम इत्यादिकं न करणीयं तर्हि अस्य 64 परिमितम् अस्य पूजनं अस्य पुरश्चरणं भवति। तावदभिर्लक्ष्यैः सिद्धिः समीरिता चास्य मनोः। तो पुरश्चरणं यद्यपि एवं भवति तावद्भिर्लक्ष्यैः अधिकृतिरायुतैः तत्र अधिकृतिरायुतैः नाम 10 तावत् सहस्रैः सहस्राणां 10,000 गुणितं भवति कति 32 परिमितं। तो अस्य 32 परिमितं पुरश्चरणं भवति। तो यदि होम तर्पण मार्जन षडंगोपासनायां जपः होमः तर्पणं मार्जनं दीपदानम् और ब्राह्मण भोजनम् इत्यादीन आहत्य यदि क्रियते तर्हि भवति केवलं 32,000,000 और यदि न क्रियते तर्हि 64,00,000 परिमितम् अस्य अनुष्ठानं कृते सति भगवान् नृसिंहः प्रसीदति। विधाय तद्बीज विशिष्टकर्णिकं सहलाष्टकम् सुलक्षितं मण्डलमन्यलक्षणैर्विधाय तस्मिन् कलशं प्रपूह्य च तद्बीज विशिष्टकर्णिकं कमलदलं निर्माय तस्य कर्णिकायां क्षरौम् इति नृसिंहबीजं विलिख्य चतुर्वर्ण लसत् चतुर्वर्ण लसितम् चतुर्वर्ण अर्थात चतुर्वर्ण लसत् दलाष्टकम् अष्टदलपद्मं चतुर्वर्ण अर्थात चतुर्वर्ण चतुश्चतुर्वर्ण इत्यस्य अर्थः अनेन किं कृतम् तो एतावदग्रे पठ्यते भव्यभट्टजी। जी रामेश्वर। सुलक्षितं मण्डलमन्यलक्षणे विधाय तस्मिन् कलशं परपूर्यन्त यथोक्तमार्गेण समर्पिताष्टकं सहस्रसङ्ख्यं तजपेन्मनं तदा त्रिरूर्चनं मन्त्रमथाभिषेचयेत्। अयमेघः मृत्यो प्रतिमुच्यते मुखात् वर्णान्त्यानलभुवनबिन्दुभिरुक्तं नृसिंहबीजमिदं तन्नास्ति शून्यगमना मन्त्रविदा साधितेन यत् साध्यं ऋष्यादिकमपि पूर्ववदङ्गं बीजेन दीर्घयुजा ध्यानार्चनादिकमयमन्यते शेषं सामान्यं स्यात् विभानुरूपतो स्नै दातव्या दक्षिणा च निजगुरवे गानप्रदानकर्तरे न च कार्यं वित्शास्खे ममलभिया प्रीणयित्वा गुरुमात्मशक्त्या सम्पूजयेद्दीप्तवरान् यथावत् तत्त्वै हितं शुद्धिमवाप्य शुद्धं परं परत्रापि पदं समेति दूर्वात्रिकैरष्टसहस्रसङ्ख्यैराराध्य मन्त्रे जुहुयात् दत्तात् तु शान्तिं प्रयन्त्येव तदोपसर्गा आपो दान्ता इति चक्रुति स्यात् उत्पाते सति महती कुपद्रवाणां होमोऽयं भवति च शान्तिदो नराणां यद्वान्यनिज मनसेत्पितं च कामम् अन्यथा न यदि उत्पातः भवति तो नृसिंह मंत्रराजस्य होमेन उपर्युक्तेन होमेन दुर्वातिकैः 8,000 संख्या होमेन उपद्रवाणां शान्तिर्भवति। उपद्रवाणां शान्तिर्भवति। शान्ति अच्छा शान्तिं प्रयान्त्येव तदोपसर्गा आपो हि शान्ता इति च श्रुतिः स्यात्। आपो हि शान्ताः आपो हि शान्ता इति च श्रुतिः स्यात्। वेदमन्त्रे आपो हि शान्तिः आपो हि शान्ता एवं वेदमन्त्रे लिखितम्। तो अस्य जले आहुतिः दीयते। दूर्वाखण्डेभ्यः
कलशे उपर्युक्तरीत्या कलशं संस्थाप्य तत्र वैष्णवं पीठं परिकल्प्य अष्टदलं परिकल्प्य तस्य कनिकायां नृसिंहमन्त्रराजं क्षरौं लिखित्वा अग्रे अस्य उद्धारः भविष्यति। तस्मिन् कलशं संस्थाप्य दूर्वादलैः दूर्वाङ्कुरैः तस्मिन् नृसिंहमन्त्रराजेन आहुतिः दत्ते सति किं भवति उपद्रवाणां प्रशमः भवति। तो अप्सु जुह्यात् इत्यपि वर्तते। केवलं यतो वह्निर्भवति अप्सु ज्योति वह्नि अग्नितत्त्वं जलेपि भवति। कराग्निश्च महाग्निश्च जलाग्निश्चैव कराग्निः भवति, हस्ते अग्निः भवति, जले अग्निः भवति, महाग्निः भवति। कराग्निश्च जलाग्निश्च महाग्निश्चैव सन्निधौ अग्नित्रय सन्निधानेन त्रिप्रकाराग्निः भवति। कराग्निः भवति अंगुष्ठमूले, जलाग्निः भवति जले यस्मिन् हूयते तर्हि एव शास्त्रेषु जलेऽपि आहुतयः दीयन्ते। जले होमः जलेऽपि होमः विधीयते। अप्सु जुह्यात् तो जले होमः विधीयते। द्वितीया भवति आपो हि शान्ता इति श्रुतिः शान्त्यर्थम् अप्सु होमः विधीयते। यत्र शान्तिः अपेक्षते यदा तत्र शान्त्यर्थं जले होमः क्रियते। यद्वा अन्यन्निजमनसेप्सितां च कामं तत्प्राप्नोति अखिलनिर्णां प्रियश्च भूयात्। यद्यत् स्वमनसि ईप्सितं कामं स्यात् शान्त्यर्थं पुष्ट्यर्थं शत्रुनिग्रहार्थं यद्वा अपत्यादिकामः तत्सर्वम् अपि अनेन होमेन प्राप्यते। अच्छा, दुःस्वप्नार्थं दुःस्वप्नेष्वपि दृष्टेषु अवशिष्टा जागृता निशानेया जपमानम् अस्त्रशक्त्या सुस्वप्नो भवति तत्क्षणात् एव। दुःस्वप्ननाशनम् अपि भवति नृसिंहमन्त्रराजः। तो यदानीं रात्रौ दुःस्वप्नं दृष्टं तदानीम् उत्थाय पुनः शयनं न कुर्यात्, अस्यैव नृसिंहानुष्टुप्मन्त्रराजस्य जपं कुर्यात्। तेन न केवलं दुःस्वप्नजन्यं दुष्कृतं नश्यति, दुःस्वप्नजन्या भीतिः नश्यति, किन्तु सुस्वप्नमपि भवति। चरन् वने दुष्टमृगा हि घोर व्यालाकुले मन्त्रमिमं जपेत्यः असाधितं साधितमेव तस्य न विद्यते भीर्बहुरूपजाता। भगवतः नृसिंहस्य अरण्ये प्रान्तरे घोरे तत्सुभिः परिवारिते किं वर्तते, महाभारते विवर्तते नामभिरमां प्रकीर्तयेत्। मम नाम स्मरणात् सर्वापि आधयः व्याधयः भीतयः अपगच्छन्ति। अस्य साध यदि पुरश्च अग्र रक्षोघ्नत्वात् अस्य पृथक् साधना यद्यपि न कृतं पुरश्चरणादि विहीनम् अपि यदि मन्त्रं किं न स्यात्, असाधितम् अपि स्यात् किं न स्यात्, साधितं यदि साधितं तर्हि तु किमु वक्तव्यम्, असाधितम् अपि यदि न स्यात् तस्य वने मृग अहि सर्पादि घोरव्यालादि आकुले एवं विधे वने चरन् एनं मंत्रं यदि जपति शुक्रं वीरं महाविष्णुं जलन्तं सर्वतोमुखम् एनं मंत्रं यः जपति तस्य न विद्यते भीर्बहुरूपजाता। नानाविधाया भीतिः भीतयः सन्ति अरण्यकान्तारे सा सा भीतिः अस्मै न बाधते। असाधितं साधितमेव तस्य अभयदजपः। सिंहव्याघ्रानुयातो वा वने वा वनहस्तिभिः किं चण्ड्यामपि वर्तते। तस्युभिः पीड्यमानो वा नामभिरमां प्रकीर्तयेत्। सर्पादिविषनिवृत्त्यर्थम् अभिषिञ्चनम्। तृतीयः काम्यप्रयोगः वर्तते। 8सहस्रं परिमितं नृसिंहानुष्टुप्मन्त्रं जप्त्वा कलशेन आप्य अहिविषार्थम् अभिषिञ्चेत। कलशे जलं संभृत्य अष्टोत्तर 8सहस्र अर्थात् अष्टाधिक 1सहस्र मंत्रस्य नृसिंहमन्त्रराजस्य जपेन तत्र तेन जलेन विषार्थम् अभिषिञ्चेत। अतिविषमेण विषेणाभ्यसो मुक्तः सुखी भवति। यदि अतीव विषमः विषः अपि किं न स्यात्,
विषमः अपि विषः किं न स्यात् तेन स मुक्तः अभिषिक्तः तत्क्षणात् मुक्तः भवति। विषाणाम् एता प्रथमस्तु आसीत् केवलं सर्प व्यालविषयकं विषः। इदानीं मूषकलूता वृश्चिक बहुपादाद्युद्भवं विषं समयेत। स्थावराणि जङ्गमानि कृत्रिमाणि यानि विषाणां रूपाणि सन्ति तेषु मूषिकाजन्य विषम् अपि भवति। लूता लूता भवति मकड़ी इति देशभाषायां। तस्मिन्नपि यस्य उपरि निष्ठीवति तस्य तत्र बाधा जायते तस्य त्वचि किं किं व्रणं भवति। लूता वृश्चिक बहुपादः भवति कानखजूरा इति देशभाषायाम्। येषाम् अपि विषम् अपि अष्टोत्तरशतजापात् मनुरयम् अभिमन्त्रितश्च न एतत् तत्र यथोक्तं यथा पुरा उक्तं कलशे जलं संभृत्य अष्टाधिकसहस्र मन्त्रेण अभिमन्त्र्य अभिषिञ्चेत् चेत् तस्य विषं नश्यति। तदनन्तरम् अष्टोत्तरशतजपेन अभिमन्त्रितं भस्माद्यं भस्ममादाय अष्टोत्तरशतजपवारम् अभिमन्त्र्य सशिरोक्षिकर्ण हृदगलकुक्षि रुजाज्वरविषसर्पमिहिताः सर्प वमिहिक्काः मन्त्रोषध अविचारिककृतान् विकारान् अयं मनुः शमयेत। यदैव अस्माभिः अनुभूतः प्रयोगः वर्तते किन्तु साधितः स्यात्। शिरः शूलम् अक्षिशूलं कर्णशूलं हृदयशूलं कुक्षिशूलं रोगः ज्वरः विसर्प वमिः वमनं विसर्पणं वमिः विसर्प इति विसर्पः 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 विसर्प सर्प एव विसर्पः वा? ज्वरविसर्प वमिहिक्का विसर्पः भवति। विसर्प इति कश्चित् रोगविशेषः। विसर्पः रोगविशेषः। विसर्परोगः हिक्का वमनम् अर्थात् छर्दिः हिक्का और मंत्रादिभिः परप्रयुक्त मंत्राणां दुष्प्रभावः परदत्त औषधीनां दुष्प्रभावः आभिचारिकपरैः यत् मारणं मोहनम् उच्चाटनादिकं कृतं तत्सर्वम् अयं मनुः नृसिंहमन्त्रराजमनुः शमयेत। नरहरिवपुषात्मना गृहीतं हरिणशिशुं निजवैरिणं विचिन्त्य क्षपतु क्षिपतु गगनतः क्षितौ सुदूरं यमनुदिनं प्रति चाट्यते समासा। अच्छा इदानीम् उच्चाटनप्रयोगः। तो नरहरिवपुषात्मना गृहीतं मम आत्मा सर्वभूतात्मा भगवान् श्रीहरिः नृसिंहरूपेण अवतीर्णः सर्वादौ एवं ध्यायेत्। तदनन्तरं साध्यः यस्य उच्चाटनादिकं करणीयं स हरिणशिशुः हरिणपूतम् एकं ये निरीहः ये सिंहस्य पुरतः यदा कश्चित् हरिणशावकः स्यात् चेत् तादृशं स्ववैरिणं चिन्तयेत्। और क्षिपतु गगनतः क्षितौ सुदूरं भगवान् तम् उत्थाप्य और आकाशात् दूरं दूरं क्षिपति इति भावयन् यदि नृसिंहमन्त्रराजस्य जपं कुर्यात् चेत् तेन प्रतिदिनं कुर्यात् यावत् कार्यसिद्धिर्न भवति तावत् न विरमेत। प्रतिचाट्यते समासात् एकमासानन्तरं तस्य मतिविभ्रमः जायते स उच्चाटितः भवति उच्चाट्यते। याञ्च दिशं प्रति मनुना क्षिप्तौ असौ तां दिशं प्रयात्यचिरात्। तो मंत्रेण यस्मिन् दिशि नृसिंह भगवतः नृसिंहात्मानं विचिन्त्य स तं वैरिणं शिशु हरिणशावकं विचिन्त्य गगनात् उपरि
निक्षिप्यते भगवतः इति भावयन् यस्मिन् दिशि तस्य हरिणपूतस्य निपातः भवति तो आदौ गगनम् उपरि निक्षिपति तो यस्मिन् दिशि तस्य निपातः भवति तो रिपुः भ्रान्तचित्तः सन् तस्मिन् दिशि एव उच्चाटितः सन् तस्मिन् दिशि प्रयाति पुत्रकलत्रधनादीस्त्यक्त्वा न पुनर्निर्वृत्तये सहसा तस्य पुत्रकलत्र धन इत्यादीन् निवृत्तये स पुनः स्वगृहं नायात् यदिरभिनव यतो हि यतिः एवं विधा उच्चाटिताः अन्त्याश्रमे न प्रावेशन्ते अत्र तो महद् नित्यानित्यवस्तुविवेकः अपेक्षते विवेकः वैराग्यम् इहामुत्र फलेषु भोगेषु वैराग्यम् अपेक्षते शमदं प्रति तितिक्षा श्रद्धा समाधान तितिक्षा इत्यादिकं मुमुक्षुत्वम् अपेक्षते तदनन्तरं भवति अन्त्याश्रमे प्रवेशः यह एवं विधा उच्चाटिताः सपुत्र कलत्र धनादीन् त्यक्त्वा न पुनर्निवृत्तये सहसा पुनः स्वगृहं न आयाति किन्तु यदिरपि न भवति नरहरिवपुषात्मना निजानीं खरनखराग्रसमग्रभिन्नदेहं क्षणमिव निहतं विचिन्त्य खादन्निव जपताम् अनुमेषनाशमेति मारणं प्रोक्तं मोहनं न इदानीं मारणम् उच्यते मोहनं प्रोक्तम् उच्चाटनं प्रोक्तम् इदानीं मारणम् उच्यते नरिहर आत्मानं सर्वादौ स्वात्मा भेदेन भगवतः नृसिंहस्य चिन्तनं विधाय तदनन्तरं स्वशत्रुं निजानीं खरनखराग्रसमग्रभिन्नदेहं खरदीव तीक्ष्णनगरेभ्यः तस्य रिपोः शरीरं भेदयन् छिन्नं भिन्नं कुर्वाणः भगवान् सिंहः ध्यायते तो क्षणमति निहतं विचिन्त्य तदनन्तरम् एवं भावे स तु मृतः तो खादन्निव विचिन्त्य खादन् स भगवान् नृसिंहः तं नखरेभ्यः विदीर्य खादति एवं विचिन्त्य जपतां मनुमेष एनं मन्त्रं जपन् नाशमे स शत्रुः नूनं नश्यति इति यत्र मारणं प्रोक्तम् पूर्वोदरे मृत्युपदे विधाय निजसाध्यनाम मन्त्रितमः घोरेण चक्षुषा तं दहन्निवालोक्य जपत सप्तदिनम् पूर्वोदरे मृत्युपदे विधाय साध्यनाम नृसिंहं भीषणं मृत्युं नमाम्यहम् तो मृत्यु इत्यस्मात् पूर्वं साध्यनाम गृह्णीयात् तो साध्यनाम सम्पुटीकृतेन मन्त्रेण यदि जपेन क्रूरेण चक्षुषा तं दहन्निवालोक्य क्रूरचक्षुषा यदा भूतोत्सादनकाले किं भवति पार्ष्णिघातेन त्रिवारं भूमिः प्रह्रियते छूटिकादानेन अन्तरिक्षचराः विघ्नान्युच्चाट्यन्ते और क्रूरदृष्ट्यवलोकनेन द्युलोकस्थानां विघ्नानाम् उत्सादनं क्रूरचक्षुषा तं दहन्निव क्रूरचक्षुषा घोरेण त्वाङ्गिरा चक्षुषा ध्यायामि एकः अथर्ववेदे मन्त्राः सन्ति क्रूरचक्षुषा उत्तुदशिमिजावरी गिरिगुङ्ग्रनुप्रवेशया घोरेण त्वा अंगिरसा चक्षुषा प्रेक्षे दहन्निवालोक्य मम चक्षुषा घोरचक्षुषा अवलोकितः स तु शत्रुः दग्धः एवं भावयन् किं भवति सप्तदिनाभ्यन्तरे शत्रोः निग्रहः भवति म्रियते दिनशोऽष्टोर्ध्वसहस्रं म्रियते विपुरस्य नात्र संदेहः यदि 8,000 प्रतिवारम् एवं ध्यायमानः जपं कुर्यात् तस्य शत्रुः नश्यत एव मारणकर्मणशस्त्रं क्रियते यद्यदयुतमत जपयेत् शान्त्यै यदा शेनयागादिभ्यः प्रतिषिद्धेभ्यः जन्यं प्रत्यवायः प्रायश्चित्तेन प्रशम्यते प्रायश्चित्तं जुहुयात् शेनयागः शेनरूप अस्ति शेनस्य अस्थीनि
संकलाय एक लक्ष सपाद लक्ष शेन अस्थीनि शेन पक्षिणः अस्थीनि आदाय तेभ्यः सुमित्र्यानापो घदयः सन्तु दुर्मित्र्याः तस्मै सन्तु योऽस्मान्त्वेष्टि च वयं दिक्मः ॐ फट् स्वाहा इति अनेन ते भवन्ति लौहितोष्णीषा ऋत्विजाः तेषां यदानीं शेनयागः क्रियते तदानीं रक्तवर्णम् उष्णीषं धार्यते लौहितौष्णीषा ऋत्विजाः शेनयाग एवं सुपादलक्ष आहुतिः दत्वा तदनन्तरं तस्य यदि शत्रुनिग्रहः भवति शत्रुः नूनं भवति तत्र अर्धवादः नास्ति अत्र तो शत्रुनिग्रहानन्तरं तज्जन्यं प्रायश्चित्तानुष्ठानजन्यं पातकं प्रायश्चित्तेन निवर्तते तत्कृते कृस्य चान्द्रायणादिकं विधाय पुनः क्षमापय्य तदनन्तरं यथावत् भवति नो चेत् शतजन्मनि चाण्डालः मृतश्वः चाव्यायते एकशतजन्मपर्यन्तम् आभिचारिकाः चाण्डालाः भवन्ति चाण्डालाः जायन्ते तदनन्तरं ते श्वाः मृतश्वः चाभिजायते तर्हि एव यत्र ये शाकलद्वीपिनः और अन्ये ये आभिचारिकाः भवन्ति ते गर्हिता मन्यते वश्याकृष्टविद्वेषणमोहोच्चाटनादिकं यदि वाञ्छेद तदर्हया तत्प्रतिपत्या तदकर्मप्रसादयेन मन्त्री मारणकर्म न शस्त्रं यदि यदि क्रियते आयुधमतजपेषां ते तत्र ये अस्य किं भवति औषधं विषमौषधं यद्वा ये कूपनिखानकन्यायेन कूपनिखननन्यायेन कूपं निखनन् यद् धूलिपांसुलादिभिः मलीमसः निखानकः ततः एव निर्गतेन जलेन शुद्धः भवति एवं मन्त्रप्रयोगेन अत्र प्रायश्चित्तादौ प्रवृत्तः तज्जन्यप्रायश्चित्तप्रशमनार्थम् अपि तमेव मन्त्रं जपेत यदि यदि अयुधम् अथ जपेत् शान्ते अस्य 10,000 मन्त्रजपेन प्रायश्चित्तादि निषिद्धकर्मजन्यं पातकं प्रशाम्यते वश्याकृष्टिद्वेषणमोहोच्चाटनादिकम् उच्चाटनादिकानि यदि वाञ्छेत यदि एवं कुर्यात् तदर्हया प्रतिपत्या तत्तत् कर्म साधयेत् मन्त्री तो तथापि यदि क्षुद्रकर्मसु निषिद्धकर्मसु अस्य मन्त्रस्य विनियोगतमपक्षे तु नैव कुर्यात् तमपक्षे भगवतः नृसिंहस्य प्रसादद्वारा प्रतिबन्धानां क्षपणं स्यात् यद् अस्य मन्त्रस्य क्वचित् तत्त्वम् अशीति महावाक्यस्य असिपदस्य अपि अधिदैवतरूपेण भगवतः नृसिंहस्य अनुष्ठानं क्रियते तस्य फलं सदाशिवसायुज्यम् शिवसायुज्यार्थं ये मन्दमथ्याः महावाक्यार्थम् अधिगन्तुं न शक्नुवन्ति ते केवलं जपन्त्येव तो तेषां कृते नृसिंहस्य भगवतः पृथ्वीद्यणुकाभ्यां नमः अब्द्यणुकाभ्यां नमः तेजद्यणुकाभ्यां व आकाशद्यणुकाभ्यां पृथिव्यप्तेजवायु आकाशद्यणुकाभ्यां नमः एवं कृते अस्य मन ऋषिः नृसिंहदेवता पदद्वयोः ऐक्यस्य अनुसन्धानाय अतीव उत्तमपक्षः नृसिंहमन्त्रराजस्य अनुष्ठानं जपः मध्यमपक्षे ऐहिकम् ऐश्वर्यादिकम् अपि सम्पाद्यते जघन्यपक्षे भवति आभिचारिकम् तथापि यदि वाञ्छेत तो तदर्हया प्रतिपत्या तत्तदकर्म साधये दिनमनुदिननाथं पूजयित्वा दिनादौ नरहरिमपि सम्यक् प्रोक्तमात्रे मार्गेण मन्त्री सकामः वा अकामः सर्वकामो वा मोक्षकामो दारधि तीव्रेण भक्तियोगेन अग्रे किं वर्तते तीव्रेण भक्तियोगेन यजेत पुरुषोत्तमम् तीव्र भक्ति योगेन पुरुष अकामः वा सकामः वा यदि सकामः तत्र उक्तं बाह्यकुबाह्यनक आलसो तत्र माङ्गल्यं सदैव भवत्येव नाम जपत मङ्गलदिशि दशौ यदा कथञ्चित् भगवन्नाम्नः पारायणेन तत्र माङ्गल्यं भवति तत्र सकामः वा अकामः वा यदा कथञ्चित् जपेते तत्र
रक्षिष्यति इति विश्वासः इति उपरि प्रोक्तम्। रक्षिष्यति इति विश्वासः उपरि प्रोक्तम्। गोतृत्ववर्णे गोतृत्ववर्णम् और प्रतिकूलस्य अनुकूलस्य संकल्पः प्रतिकूलस्य वर्जनम्। अग्रे किं वर्तते एकः न स्मर्यते। गोप्तृत्वं वर्णीयत्वं और रक्षिष्यति इति विश्वासः षड्विधा शरणागतिः। गोप्तृत्वं भवति तत्र ऐहिकम् अर्थात् योगक्षेमस्य वाहकत्वं भगवतः नृसिंहस्य भवति। अत एव सकामः अपि जपेत् तर्हि आपाततः भगवतः प्रसादार्थमेव भवति। यदि निष्कामः जपेत् तर्हि तु किं वक्तव्यम्। ज्ञानी तु आत्मेव मे मतम् इति भगवता प्रोक्तम्। न्यासोक्तेन स्थानेषु अपि न्यसेत् भस्मना च मन्त्राणाम् अखिलोपद्रव शांति संपत्ति वांछितार्थसिद्ध्यै च अथ परराष्ट्रजयेच्छो। तो न्यासोक्तेन स्थानेषु पुरा न्यासोक्त अंगुष्ठ तरणि मध्यमानामिका कनिष्ठिका कर्दलकल्पिष्ट हृदय शिरा शिखा कवच नेत्र अस्त। एषु न्यासोक्त स्थानेषु यदि भस्मनान्यसे मंत्रवर्णान् भस्मनान्यसेत तत्र भस्म इति श्रोत्रियागारात् आनीतं भस्म यद्वा अत्रैव आहुति नृसिंहमन्त्रराजस्य आहुति यत्र दीयते तज्जन्येन भस्मना मन्त्रान् यदि न्यासः क्रियते तो उपद्रवाणां शान्तिर्भवति और वाञ्छितार्थः प्राप्यते संपत्तिश्च प्राप्यते। अथ परराष्ट्रजयेच्छो राज्ञः कुर्यात् प्रयोगविधिमेवं नरहरिमपि विधिना तं हिरण्यकशिपुद्विषं समभ्यर्च्य। तो राष्ट्र यदि परराष्ट्रं विजिगीषति तो राज्ञा किं करणीयं नरहरिम् अपि विधिना तं हिरण्यकशिपुद्विषं समर्प्य। द्विषं हिरण्यकशिपो यत्र उपक्रियते यत्र यं विजिगीषति तं रिपुपक्षं हिरण्यकशिपु इति भावयन् और नृसिंहं भगवन्तं नृसिंहं हिरण्यकश नरः तत्तं निगृह्णन् विचिन्त्य पुरस्ताद् वीर्यवन्निधाय वह्निं तस्य पुरस्ताद् भगवतः नृसिंहस्य एवं विधस्य पुरतः वह्निं निधाय विभीतकतरुकाष्ठे विभीतकः भवति विभीतक इति ठूहर इति देशभाषायां भवति। ठूहर नाम विभीतकः। विभीतक वृक्षस्य काष्ठैः विभीतक इत्यस्य अर्थः विभीतकतरुकाष्ठम्। अत्र विभीतक इत्यस्य सरकण्डा इति अर्थः कृतम्। विभीतक सरकण्डा इति भवति वानीरः। सरकण्डा वानीरः भवति। तो भविजी मेघदूतं पठितं न पाविबलना मेघदूतं न पठितं। मेघदूते वानीरः इति पदम् आयाति। वानीरः यदि देशभाषायां सरकण्डा रिङ्गाल् इति पदवाच्यम्। विभीतक भवति। विभीतकतरुकाष्ठे विभीतकः ठूहर इत्यस्य काष्ठं भवति वृक्षः। विभीतकतरुकाष्ठैः उज्ज्वलिते च ज्वलने समूलतूलैः शरेधमशतदशकैः खादन्निवोच्चरेन् मनुमरीन् भिन्दन्निवक्षिपेत् समिधा। क्रुद्धः क्रोधेन आरभट्या रौद्ररूपं क्रूरदृष्ट्या विलोकयन्
तत्र तस्य विविधगतरुकाष्ठसमिधं तस्मिन् तस्मिन् हुनेत क्षिपेत उद्वा परराष्ट्रेभ्यः प्रतनां सन्नाह्य सम्मुखे तस्याः निगनन्तं रिपुसेनां स्मरे नृसिंहम् एवं ध्यायमानः यद्भवान् नृसिंहः अतीव विकटः आकरः पर्वताकारः सन् परराष्ट्राणां प्रतनां सेनां सन्नाह्य सम्मुखे निघ्नन्तं दलनं करोति परराष्ट्रस्य सेनायाः रिपुसेनां मारयन् भगवन्तं नृसिंहं संस्मरन् पुरेव दितितनया यथा दितितनयाः दैत्याः दैत्यानां पुरतः यथा भगवान् इन्द्रादीनां तत्र पराक्रमः भवति यावत् जितारी रेष्यति नृपतिः तावत् जपि स्मरन् देवम् दितितनयान् रिपुसेनां यावत् जितारि यावत् हरिः न विजितः तावत् एवं ध्यायमानः होमादिकं कुर्यात् नृपतिः कुर्यात् यतो हि नृपतीनां कृते सैन्यकर्मणि नृपतयः तत्र न गच्छन्ति सेनाधिपतयः गच्छन्ति सेनाधिपतयः सेनायां तत्र युद्धे गच्छन्ति और राज्ञः यदि राजा नृसिंहभक्तः तेन तावत् होममात्रं करणीयम् एवं विधं रिपुं ध्यायन् होमं कुर्यात् यावत् कार्यसिद्धिर्न भवति सेन्द्रासुरासुरक्षो यक्षानपि जयति का कथा मनुजैः ಈ परराष्ट्रे यः मनुष्यराजा स्यात् चेत् तो तस्य तु वराकस्य का कथा इंद्र सुर असुर यक्ष रक्ष यक्षान्नपि स जेतुं समर्थः जयति एता श्रीकामः श्रीप्रसूनैः ये शत्रुनिग्रहार्थं परराष्ट्रविजिगीषोः राज्ञा यत् करणीयं नृसिंहमन्त्रः किन्तु अत्र नृसिंहमन्त्रराजे दीक्षितस्य तत्र साधितः असाधितः वा आपत्तिक्रिया आपदि अत्र भेदः सुष्ठुतया ज्ञातव्यम् तत्र लिखितम् आपदि किं करणीयं स्मरणीयं चरणकमलमम्बाय स्मरन् ममैतत् चरितं नरो मुच्येत सङ्कटात् तत्र आपदि निपतितः वने यदि आपत्तिः आयाति तर्हि यद्यपि मनुः न साधितः पुरश्चर्यादिविहीनः अपि यदि अनेन मनुना भगवन्तं नृसिंहं स्मरति तेन तस्य सम्यक् रक्षा भवति अनापदि तु यथावत् तन्त्रस्य साधनादिकम् अपेक्षते इहापि काम्यकर्मसु विहितपुरश्चरणस्य इव अधिकारः स एव राजा नृसिंहमन्त्री दीक्षितः सन् तस्य नृसिंहमन्त्रस्य एवं विधम् अनुष्ठानं नृसिंहमन्त्रम् एवं प्रकारेण नृसिंहमन्त्रम् अनुतिष्ठन् सः इंद्र असुर यक्ष रक्षानपि जयति मनुष्याणां तु काक एतावता विजिगी परराष्ट्रविजिगीषोः राज्ञा किं करणीयम् इति व्याख्यातम् श्रीकामश्रीपसूनैः दशकमतशतानां हुनेद्बिल्वकाष्ठैः तत्पत्रैर्वा प्रसूनैः सुमतिरथसमिद्धिर्फलैर्वा तदीयैः पुत्रेप्सुः पुत्रजीवेन्धन जितदहने तत्फलैर्वा सहस्रैर्दुर्वाभिस्वायुषे बृताद् अभिमतमखिलं प्राप्नुयान् मन्त्रजापि यदि श्रीकामी समृद्धि धन विभवादि कामुकः सन् सः शतानां दशकम् अर्थात् 1,000 बिल्वकाष्ठैः तं हुनेत अच्छा स्वतंत्रोपास्तो लक्ष्मी श्री उपासकः बिल्ववृक्षं न चिन्त्या एवं नियमः वर्तते किन्तु यदि नृसिंहमन्त्रराजम् अनुतिष्ठन् तस्मिन् हूयते वह्नौ हूयते तर्हि तु छेदने दोषः नास्ति नो चेत् समित्काष्ठः तस्मात् आयास्यते तत्पत्रैर्वा प्रसूनैः सुमतिरथसमितिभिः फलैर्वा तदीये बिल्वपत्रस्य पुत्रेप्सुः जीया पोता पुत्रजीव इति नामधेयेन इति नामधेयवृक्षस्य समित्काष्ठं वह्नौ जुह्यात् तत्फलैर्वा जीया पोता पुत्रजीव इत्यस्य फलैर्वा जुह्यात् 1,000 वारं
सहस्र दुर्वाभिस्वायुषे प्राद अभिमतमखिलं प्राप्नुयात् मंत्रजा। एक सहस्र दुर्वाभिः यदि हूयते तर्हि तत्सतु दीर्घायुर्भवति। अभिमतमखिलं प्राप्नुयात् मंत्रजापि। ब्राह्मीं भजां वाष्टशताभिजप्तां प्रातः समत्यान्हरिं विचिन्त्य। अष्टोत्तरशतवारम् अस्य मंत्रेण नरसिंहनुष्टवमन्त्रेण ब्राह्मी वचां वा। एक ब्राह्मी वृक्षः, ब्राह्मी एक भवति पादपं, तस्य पर्णेभ्यः ब्राह्मी घृतम् इत्यादिकं निर्मीयते। ब्राह्मी वा वचां वा इति प्रकारा वचा भवति। एक कटुवचा और मृष्टवचा। कटुवचा वामकं भवति, तस्य भक्षणं न क्रियते। मृदुवचा यद्वा मधुरवचा भवति, तस्य अष्टोत्तरशतवारं तस्योपरि मन्त्रजपं कृत्वा अभिमन्त्र्य प्रातःकाले नृसिंहं ध्यायमानः यदि तस्य सेवनं क्रियते संप्राप्य मेधां सतु वेदशास्त्र निष्णातधी स्यात् अभिवत्सर। एकवत्सरपर्यन्तम्, एक वर्षपर्यन्तम् एवं कुर्वतः किं भवति, मेधाजननं भवति। वेदशास्त्र इत्यादिषु तस्य सतु निष्णातः जायते। युक्तै अस्य उपासकः आसीत् खलु श्रीधर स्वामी, श्रीधर स्वामी। श्रीधर स्वामी ब्राह्मणः आसीत्, ब्राह्मणबालकः आसीत्। तेन किन्तु दुर्ब्राह्मणः और मन्दबुद्धिः आसीत्। तेन उपनयनानन्तरं गायत्रीमन्त्रमपि कण्ठस्थं न कृतम्। स इतस्ततः तथैव कालं क्षपयति स्म। केनचित् महात्मना नृसिंहमन्त्रराजस्य उपदेशः कृतः। स तेन अतीव तस्मिन् मन्त्रे अतीव संलग्नः सन् गुहायां गत्वा उग्रं वीरं महाविष्णुं दुरन्तं सत् अहर्निशम् आम्रेडति स्म। तन्मन्त्रराजम् आम्रेड्य भगवान् नृसिंहः तस्योपरि अतीव प्रसन्नः जातः। तेन तेन अतीव पाण्डित्यं प्राप्तम्। अस्य मन्त्रप्रभावेण भगवन्तं नृसिंहं प्रसाद्य तेन श्रीमद्भागवतस्य श्रीधरी टीका लिखिता। स पुरा अतीव मूर्खः आसीत्। कदाचित् पादत्राणे तैलं संभृत्य आनयति स्म, कदाचित् विचित्रं विचित्रं व्यवहरति स्म। किन्तु नृसिंहमन्त्रराजस्य जपेन एकवर्ष परिमितेन सतु अतीव वेदशास्त्रनिष्णातः जातः। उक्तै किमत्र बहुभिर्मनुना मुनैव सम्प्रार्थितं सकलमेव लभेद विधिज्ञः। तस्मादमुं भजत तत्प्रतिपन्नचित्ताः संसारसागरसमुत्तरणार्थिनो ये संसारसागरम् उत्तितीर्षति। और यह किं बहुना किमुक्तेन, किं बहुना सकलम् एव सम्प्रार्थितं विधिज्ञः शोभते किन्तु नात्र सकामत्व विडम्बनो। श्रीमद्भागवतस्य महात्म्ये वर्तते। किन्तु येषां सकामत्वं वर्तते तेभ्यः विधि आज्ञा अक्षरशः पालनीया। अतएव प्रोक्तं विधिज्ञः। सकलमेव विधिज्ञः सकलमेव सम्प्रार्थितं प्राप्त। तस्मादमुं भजत तत्प्रतिपन्नचित्ता। भगवतः नृसिंहस्य शरणापन्नः सन् एनं मन्त्रं जपत संसारसागर समुत्तरणार्थिनो यः पाशाङ्कुशान्तरितशक्तिनृसिंहबीजं। पाशः भवति आम्, अंकुशः क्रोम्, अस्य अभ्यन्तरे शक्तिनृसिंहबीजं। शक्तिनृसिंहबीजं क्षमं वा वरमास्त्र होम फट। होम वर्म और अस्त्र फट। वरमास्त्र योग मनुदयं कथितः षडर्णः। षडर्णः मनुः भवति ओम आम क्षरोम क्रोम हिम फट, होम फट। अनेन मन्त्रेण अस्य ऋषयः वरमास्त्रयान्वयं कथितः षडर्णः ऋष्यादिका स्वभव पंक्ति कनारसिंहा वर्णैषमन्त्रनियतैः कथितं षडङ्गम्। तो अस्य मन्त्रस्य षडाक्षर मन्त्रस्य शक्तिः नृसिंहः और छन्दः भवति पंक्तिः और नारसिंहः देवता। और अस्य अव्यात निर्व्याज रौद्राकृतिरति विकृता स्योल्लसति तीक्ष्णदंष्ट चक्रं शङ्खं च पाशाङ्कुशकुलिशगदाधारणाख्यां ददानः।
रक्ताकारश्च नाभेरथ उपरिसितो दिव्यभूषा विशेषो देवोरुकाग्निनेत्रो निखिलसुखकरो नारसिंहश्चिरवः चिरंवः। तो एवं विधम ध्यानं विधाय मंत्र षडक्षर मंत्र से जप क्रियते तेनापि वक्षमाणम् अभीष्टं फलते। किंचित् कालम् अवशिष्टम् नित्याशोषिकार्णवम् अवलोकयिष्यामः। तो देव्याः आवाहने कीदृशं ध्यानं स्यात् इति एतावता अस्मिन् 10-15 श्लोकैः निरूपितं वर्तते। अच्छा ले चतुर्भुजां त्रिनेत्रां तु पञ्चबाणधनुर्धरां कर्पूरशकलोनमिश्रताम्बूलपरिपूरिताननां गूढगुलुफलद्वन्द्वां प्रपदाजितकच्छपाम्। अत्र श्रीमद् रहस्य ललितासहस्रनाम स्तोत्रे भगवत्या यादृशं रूपं वर्तते, सगुणं रूपं साकारं रूपं, तस्यैव अग्रे अनुवादः वर्तते। तनुदेहाङ्गुली भासोद्न चन्द्र नखचन्द्र विराजिता नगदीधीति सञ्चन्ना नमज्जनतमो गुणः इत्यादिवत् महामृगमदोद्धाम कुङ्कुमारुण विग्रहां सर्वशृङ्गारवैषाढ्यं सर्वालङ्कारभूषितां जगदाह्लादजननीं जगदरञ्जनकारिणीं जगदाकर्षणकरीं जगत्कारणरूपिणीं सर्वमन्त्रमयीं देवीं सर्वसौभाग्यसुन्दरीं सर्वलक्ष्मीमयीं नित्यां परमानन्दनन्दितां महात्रिपुरमुद्रां तु स्मृत्वा वाहनरूपया। महात्रिपुरमुद्रा मतांतरे महा त्रिखंडी त्रिखंडी मुद्रा एव महात्रिपुर मुद्रा इति उच्यते। महात्रिपुरेति द्वयेन आवाहन पूजारंभो विधीयते महात्रिपुरमुद्राम् इति इत्यर्थः। अत्र महात्रिपुरमुद्रां तु स्मृत्वा दिव्या वाहनवेलायाम् अन्तर्यागानन्तरम् आन्तरमुद्रा नवकमादिब्रह्माण्ड नवाधारेषु तत्र महात्रिपुरमुद्रा सर्वसंक्षोभणी सर्वविद्रावणी सर्वाकर्षणी इत्यादि नवमुद्राणाम् आधार नवकं मुद्रा वैभवम् इति भावनोपनिषत्। परशक्ति विभ्रमरूपमनुस्मृत्यान्तरम् आवाहयेत् इति भावः। तत्र महात्रिपुरा मुद्रा इति सर्वेषां तो अन्यथापि नवानां योनि सर्वसंक्षोभणीम् आरभ्य सर्वयोनिपर्यन्तानां समाहारः महात्रिखण्डामुद्रायां जायते। महात्रिपुरा अनयापि रीत्या महात्रिपुरसुन्दरया ये किं सर्व महात्रिखण्डा त्रिखण्डी मुद्रायाः एव महात्रिपुरमुद्रा इति पर्यायः सिद्ध्यते। परशक्ति विभ्रमरूपमनुस्मृत्यानन्तरम् आवाहयेत् इति भावः। सुभगे नमस्कारनियुक्ता इति सुभगे सुन्दरी नम इति नमस्कारपदम्। विद्यया आवाह्य सुभगे नमस्कारान्तया तया पूर्वोक्तया साधकेन्दो महात्रिपुरसुन्दरीं चक्रमध्ये तु सञ्चिन्त्य ततः पूजनमारभेत्। त्रिशिखाख्यां वक्षमाणलक्षणां नमस्कारां तां त्रिशिखा इति शिखात्रयं शिवाग्नि बिन्दव इति त्रिशिखां क्वचित् त्रिशिखां क्वचित् त्रिशिखाख्यां वक्षमाणलक्षणात्। शिवाग्नीतिद्वयेन पूजयेत् पूज्य देवतानाम् आदौ प्रयोज्य बीजद्वयम् उत्थरति। ह्रीं श्रीं हकार रेफानुस्वार दिनकृतवह्निबिन्दवः सकार तत्र हासाखा फ्रैंग इत्येव अत्र भवति। हसरैंग हसकृरीं हसरः आवाहिनी विद्या अस्य आवाहिनी विद्या इत्यपि अपरपर्यायः। ह्रीं श्रीं सौ महापद्मनान्तस्ते कारणानन्दविग्रहे सर्वभूतिते माता ये परमेश्वरी इति आहत्य अस्य त्रिखण्ड अच्छा त्रिशिखाख्याम् अत्र अग्रे सेतुबन्धे
त्रिखण्डाख्याम् इति लिखितम्। इत्यत्र प्रदर्शिता खण्डत्रयवती त्रिखण्डा मुद्रा एव अत्र त्रिशिखापदेन परामृता। अत्र सर्वसंक्षोभणी इत्यादि योनिमुद्रापर्यन्तं ये षोडशी मंत्रे न दीक्षिताः तेषां कृते एवं नवमुद्रा दशमुद्रा समाराध्य त्रिपुराशी इति दशमुद्राणां समाहार नवमुद्राणां समाहारः त्रिखण्डेशी इत्यस्मिन् भवति। सा एव त्रिखण्डेशी, सा एव त्रिखण्डा मुद्रा भवति। अच्छा, सेतुबन्धे त्रिशिखा मुद्रा एव त्रिखण्डी इति प्रोक्तम्। खंड इति त्रयेण सूर्यखंड, अग्निखंड, सूर्यखंड और चंद्रखंड इत्येव त्रयाणां बोधः भवति। तो त्रिखंडी मुद्रायां त्रिश्रेणां समाहारः जायते, अतएव त्रिखंडी। सेतुबन्धकारमते त्रिखंडी। महात्रिपुरसुन्दर्याः माया अर्धेन्दु समायुक्तं बीजयुगमं तथित्वं माया ई अर्धेन्दु बीजयुगमं उठित्वं मायालक्ष्मीमयं भुवनेश्वरी बीजं श्रीबीजं ह्रीं श्रीं यावत् पूज्यास्तु मातरः इति सा यावत् साकल्येन मातरः शक्तयः। मायार्धेन्दु समायुक्तं बीजयुगमं तदुत्थितं मायालक्ष्मीमयं येन तावत् पूज्यास्तु मातरः। मातरः मायालक्ष्मी तंत्रेण, अस्य तंत्रान्तरे मायालक्ष्मी तंत्र इति लिखितम्। तत्र केवलं ह्रीं श्रीं एव भवति। ऐं तत्र ऐंकारः वास्तवबीजं केषाञ्चित् पद्धत्यां न स्वीक्रियते। तत् केवलं ह्रीं श्रीं एव सर्वादौ उच्यते। यदा स्मदादि पूजनावसरे ऐं ह्रीं श्रीं सर्वसंक्षोभणी अम्बा श्रीपादुकां पूजयामि तर्पयामि। ओम ऐं ह्रीं श्रीं कं सर्वसंक्षोभणी श्रीपादुकां पूजयामि तर्पयामि नमः एवमुच्यते। तत्र केवलं ह्रीं श्रीं सर्वसंक्षोभणी श्रीपादुकां पूजयामि तर्पयामि नमः इत्येव तर्पणमन्त्रं भवति। तत् सर्वेभ्यः न स्वीक्रियते। अणिमां पश्चिमद्वारे लघिमामपि चोत्तरे महिमां पूर्वद्वारे तु ईशित्वाख्यां तु दक्षिणे। यदानीं साधकः पूर्वाभिमुखः अर्चनां करोति तदानीं पश्चिमद्वारे अणिमा स्थितिर्भविष्यति। उत्तरद्वारे अकात्ये दक्षिणावर्तक्रमेण पश्चिमद्वारे लघिमा और महिमा पूर्वद्वारे, ईशित्वं दक्षिणद्वारे, वशित्व वायव्यकोणे, प्राकाम्यम ईशानकोणे। तो एवं दिक्षु विदिक्षु प्रालक्षण्यक्रमेण एतासां पूजनं क्रियते। षट्त्रिंशद्भिः पूजामाह। इदानीं षट्त्रिंशत् श्लोकेभ्यः भगवत्याः पूजायाः रहस्यम् उच्यते। अणिमां पश्चिमद्वारम् इति आपटलान्त इत्यादि आरभ्य अस्य यावत् अस्य अध्यायस्य परिसमाप्तिर्भवति तावत् एतेषां पूजनादिकं तावत् प्रतिपाद्यते। तद्वत् सिद्धीनामपि बाह्यत्रिकोणे भवति स्थितिः। भुक्तिसिद्धिं तथा ज्ञेये। अणिमां पश्चिमद्वारे, पश्चिमे अणिमा सिद्धिः, उत्तरद्वारे लघिमा सिद्धिः। अर्थात इदानीं साधकः पूर्वाभिमुखः, तस्मान् साधकस्य पुरतः भूपुरी अणिमा सिद्धिः, उत्तरे लघिमा सिद्धिः, पूर्वद्वारे ईशित्व सिद्धिः, दक्षिणद्वारे वशित्व सिद्धिः, वायव्यकोणे प्राकाम्य सिद्धिः और ईशानुकोणे प्राग्भुक्ति सिद्धि। आग्नेये इच्छा सिद्धि, आग्नेये भुक्ति सिद्धि और नैऋत्यकोणे भुक्ति सिद्धि। अधस्तात् प्राप्ति सिद्धि और सर्वकामा उपरि। ब्रह्माणी पश्चिमद्वारे ब्रह्माणी। इदानीं पश्चिमद्वारे ब्रह्माणी, उत्तरद्वारे माहेशी, कौमारी पूर्वभागे,
और वैष्णवी दक्षिण भागे, वाराही वायव्ये, इंद्राणी ईश देश के ईशान कोणे, चामुंडा आग्नेये, महालक्ष्मी नैऋत्ये। तो एवं भवति मध्य भूपुरमध्यरेखायाः ब्राह्म्यादीनां विन्यासः। कामाकर्षणरूपां च बुद्ध्याकर्षणरूपिणीम्, अहङ्काराकर्षणं च शब्दाकर्षणरूपिणीम्, स्पर्शाकर्षणरूपी च रूपां च रूपाकर्षणरूपिणीं, रसाकर्षणकर्षकरीं देवीं गन्धाकर्षणरूपिणीं, चित्ताकर्षकरीं देवीं धैर्याकर्षणजक्कारिणीं, स्मृत्याकर्षणरूपां तु नामाकर्षणरूपिणीं, बीजाकर्षकरीं देवीम् आत्मकर्षणकारिकाम्, अमृताकर्षणीं देवीं शरीराकर्षणीं तथा षोडशारे महादेवी वामावर्तेन पूजयेत्। वामावर्तेन अर्थात् सर्वादौ कामाकर्षणीम् आरभ्य बुद्ध्याकर्षणीति वामावर्तेन एतासां पूजनं कुर्यात्। मायालक्ष्मीकलाभिस्तु कला षोडशकं विदम्। मायालक्ष्मीकला, माया ह्रीङ्कारः, लक्ष्मी श्रीङ्कारः, तु तत्र ओम ह्रीं श्रीं अंकामादृणी इत्याकला श्रीपादुकां पूजां तर्पयामि नमः। एवं विधाः षोडश प्रकाराः मंत्राः भविष्यन्ति, एतेषां पूजनं क्रियते अन्तः षोडशादचक्रे। अनङ्गकुसुमादीनां पूर्वादिदिक्षु अनङ्गकुसुमा पूर्वे, अनङ्गमेखला पश्चिमे, अनङ्गमदनातुरा दक्षिणे, अनङ्गमेखला पश्चिमे, अनङ्गमदनातुरा और अनंगरे आग्नेयी अनंगरेखा, नैऋत्ये अनंगवेगिनी और वायव्ये अनंगांकुशा, ईशान्ये अनंगमालिनी, सर्वसंक्षोभणी शक्ति, सर्वविद्रावणी मुद्रा, सर्वाकर्षणकरी हलादनकरी, सर्वसमोहिनी शक्ति, सर्वस्तंभन रूपिणी इति ये सर्वसंक्षोभणी शक्ति, सर्वविद्रावणी तथा ये चतुर्दशादेव देवीनां तेषाम् अर्चन विधानस्य विचारः श्वः भविष्यति। ओम नमो अहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानंद रूपाय शिवाय परमात्मने। ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घन स्वात्म परमार्थावभेद भासिने। नारायण।